आपो जन यथा जनः शिवाय गुरवे नमः చుట్టుగా शिवाय गुरवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमण्डप उदोदशवे नमः नमस्ते अस्तु धन्मने बाहुव्यामुदते नमः यादैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतया नो रुद्रमुदया याते रुद्र शिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तवया गिरिशं ताभिषाकशीः जामुशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे పంచామృతము అవి తీసుకొని ముందు పాలు తర్వాత పెరుగు వే నమః శివాయ నమః విష్ణవే నమః ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమండప ఉదోదశవే నమః నమస్తే అస్తు ధన్మనే బాహువ్యాముదతే నమః యాతైషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యా జాతపతయా నోత్రముదయా యాతే రుద్ర శివాతమోరఘోరా పాపకాశినీ తయానస్తనువాచందమయాగిరిచండాభిజాకశీః यामुजंगिरिछन्दहस्ते विभरिशस्तवे शिवांगिरितदांगुरुमायगुं से पुरुषं जगतो शिवेन वचसात्वा गिरिशाच्छावदामसि यथा न सर्वविजगदजक्मगुं सुमनासतो अद्यवोदति वक्ता प्रथमो देव्यो विजगो अहीकुत्सर्वाण्यम्बयन् सर्वा च जातु धान्याः असोजस्ताम्रो अरुणतो मृत्सुमङ्गलः ये क्षेमागुं रुद्राविदो दिक्षु श्रुता सहस्रजो वैशाखुम् एड इमहे असव्यो सर्पत्रीलग्रीवो विलोचितः उदयनं विश्वा भूतानि दृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाजतः त्राक्षाय मीडुषे अथोजे असदत्वानोऽहं देव्यो करन्नवः प्रमुञ्चदन्वनस्मभजोरात्रिजोज्यां याश्च ते अस्तैष वःपराता भगवो वप अवतत्यतरुद्भगुं सहस्राक्षसुते सुधे निषीद्य शल्यानामुखा शिवो न सुमना भवां विज्यन्दनकवत्तिनो विशल्योवानभागं मुदान् अनेजन्नस्ये च वा आभुरस्य निषङ्गतिः याते हेतन्मे धृष्टमास्ते बभूवते तनुः तजास्मां विश्वतस्मवयक्वजापरिभुजा नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्ये दिशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिन्दराजत्विषीमते पथीनां पतये नमो नमो बभृशाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीत्रे पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्रास्तपतये वृक्षाणां पतजे नमो नमो मंत्रणे वारिजाय कक्षानां पतजे नमो नमो भवन्तजे वारिवस्कृताय औषधीनां पतजे नमो नमः चैर्घोजाजात्क्रन्दयते पत्तीनां पतजे नमो नमः कृत्स्नवीताय धावते सत्वनां पतजे नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतजे नमो नमः ककुभाय निषङ्गिने स्तेनानां पतजे नमो नमो निषङ्गिन एषु धीमते तस्कराणां पतजे नमो नमो वञ्जते परिवञ्जते स्थायूणां पतजे नमो नमो निजैर्वे परिचराचारण्यानां पतजे नमो नमः श्लोकाविभ्यो जिघागुं सभ्यो मिष्टनां पतजे नमो नमः शिवभ्यो नक्तञ्जरभ्यः प्रकुन्दानां पतजे नमो नमः त्रिधने गिरिधराय कुरुञ्जानां पतजे नमो नमः इषुमभ्यो दन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्यभ्यो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः सृजानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमः सभाभ्यश्च वापदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शिर्वाय च पशुपतये च नमो नीलग्रीवाय च द्युतिकण्ठाय च नमः कपत्तिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेधुष्टमाय च तेजुमते च नमो क्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेशाय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो नगन्याय च पुत्र्याय च नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय
वभिन्दते च नमो वर्मिने च वरोथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो तुभ्याय च हरण्याय च नमो धृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेतुतिमते धर्म सुधन्वने च नमः सृज्याय च मत्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैजन्ताय च नमः कूप्याय च अप्याय च नमो वृष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च ॐ हर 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 अंत्रे दहनीयते नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च प्राज्ञोदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णछद्याय च नमो बगुरमानाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरीकेभ्यो देवानागुमृतजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आविवत्केभ्यः द्रावेन्धदस्पदे दरिद्रन्नीललोजिताम् एषाम् पुरुषाणाम् एषाम् वचूनामावेर्मारोमोदेशाङ्गिञ्जनामवतो याते रुद्रशिवातनो शिवा विश्वाः वेदति शिवा रुद्रस्य वेदति तजानो मृडदीपते इमागुं रुद्राज तपते कपत्ने क्षयद्वीराज प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विष्णं मुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो वयस्कुधे आक्वट्टिने मृडानो रुद्रोतनो मयस्कुधे क्षयद्वीराज नमसा विधेमते यच्छन्दजोस्तमनुराज देविता ततस्याम तव रुद्रप्रणीतो मानो महान्तमुदमानो अर्पकं मानुक्षन्त उदमानक्षितं मानोपदे पितरं मोदमातरं प्रियमानः तनुवो रुद्ररीरिजः मानस्तोकेतनये मान आजुषमानो गोषुमानोऽश्वेश्वरीरिजः वीरान् मानोद्रभावितोपधीर विश्वन्नुर्वसाविधेमते आरात्ते गोग्नुदपूर्यज्ञे क्षयद्वीराज सुम्नमस्मेते अस्तों रक्षादनोति देव प्रोक्षदार सर्वजच्छद्विवरः सुहे श्रुतङ्गत्ततदय्यवानं मृगन्न भीमवृतहत्तुमुग्रं मृडाचरित्रे रुद्रस्तवानोऽन्यन्ते अस्मिन् भवन्तु सेनाः परिणो रुद्रस्य हेतुर्वृत्तुवृत्त्वेतस्य दुर्मतिरघाजो नम्बात वर्षविजवत्तेभ्यो दशप्राचेर्दश दक्षिणाः ततः प्रदेशेर्दजोदेशेर्दजोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजन् विष्मोजश्च नो द्वेष्टितं भोजं भेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकरुन्दना मृत्योर्मुक्षी यमामृतादयो रुद्रोऽग्नं व्याप्स्याः ओषधीजयो रुद्रो विश्वा भुवना विवेद तस्मै रुद्राय नमो अस्तु एते सहस्रमयिदम्बा जामृत्योमत्याय हन्तवे तां यज्ञस्य माजजाच्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येन आप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो सर्वापमृत्युर्नश्यतो आयुर्वर्धतां दीर्घमायुः इडादेवहोर्मनुर्यज्ञैर्बृहस्पतिरुक्तामदानि मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजै पितरो न वदन्तु ॐ शान्ति शान्ति शान्तिः तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरसुरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु वेदनं चन्नोऽस्मद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः